परिचय इत्यस्मिन् विषये भविष्यति। केंद्रीय संस्कृत विश्वविद्यालय पक्षतः आचार्याणां चमू कृष्णशास्त्री महोदयानाम् अत्र विशिष्य हार्दं स्वागतम् अभिनन्दनं च व्याहरामः। एवमेव विशिष्टवक्तॄणां विशिष्टातिथीनां डॉक्टर बुद्ध चंद्रशेखर महोदयानामपि केंद्रीय संस्कृत विश्वविद्यालय पक्षतः हार्दं स्वागतम् अभिनन्दनं च कुर्मः। अत्र सभागारे एकलव्य परिसरस्य निदेशकाः आचार्याः सुकान्त सेनापति महोदयाः विराजन्ते, तेषां स्वागतं कुर्मः। परीक्षा नियन्त्रकाः प्रोफेसर प्रमोद कुमार शुक्ल महोदयाः अन्ये च ये सन्ति, तेषां स्वागतं कुर्मः। अनुप्रणाल्या अस्माकं समेषां परिसराणां संबद्ध महाविद्यालयानाम् आदर्श महाविद्यालयानां ते निदेशकाः, प्राचार्याः, आचार्याः, सहाचार्याः, सहायकाचार्याः, अन्येपि कर्मचारिणः तथा सर्वे च छात्रबन्धवः अत्र उपस्थिताः सन्ति। आचार्य चमुकृष्ण शास्त्री महोदयानां व्याख्यानं श्रोतुं, डॉक्टर बुद्धचंद्र शेखर महोदयानां व्याख्यानं श्रोतुं भवतां समेषाम् एकतन्त्रेण हार्दं स्वागतम् अभिनन्दनं च विधाय कालो गच्छति, अतः संचालक महोदयम् अहम् अनुरुन्धे ते कार्यक्रमम् अग्रे सारयन्तु। धन्यवादाः आचार्याः। साम्प्रतं सत्रस्यास्य ये विशिष्टातिथयः वर्तन्ते डॉक्टर बुद्ध चंद्रशेखर वर्याः अखिल भारतीय तकनीक शिक्षा परिषद दिल्ली इत्यस्य मुख्य समन्वयकः वर्याः, तान् अहम् अनुरुन्धे यत् ते अनुवादिनी तंत्रांश परिचयः इति विषयम् अधिकृत्य स्वव्याख्यानम् उपस्थापयन्तु इति। आचार्याः बुद्ध चंद्रशेखर वर्याः। ते सन्ति बुद्ध चंद्रशेखर महोदयाः। आचार्याः अनम्यूट कुर्वन्तु यदि प्रायः न श्रूयते भवताम्। आचार्याः बुद्ध चंद्रशेखर महोदयाः यदि सन्ति कृपया अनम्यूट कुर्वन्तु, अथवा एवं कर्तुं शक्नुमः। जी जी जी, भवन्तः सन्ति वा? बुद्ध चंद्रशेखर संस्कृतं न जानाति, हिंदी अथवा इंग्लिश मध्ये सूचयतु। अच्छा अच्छा। डॉक्टर बुद्ध चंद्रशेखर महोदय मुख्य समन्वयक अधिकारी अखिल भारतीय तकनीकी शिक्षा, वे विशिष्टातिथि के रूप में हमारे बीच में उपस्थित हैं। कृपया आप इस सत्र को उद्बोधित करिए। अगर हमारी आवाज आपके पास जा रही है, कृपया अनम्यूट करके अपना अभिभाषण शुरू करें। अथवा ऐसे एतत् कर्तुं शक्यते, अथवा एतत् कर्तुं शक्यते, तेषाम् अनन्तरं कुर्मः। आदौ मुख्यवक्तॄणां व्याख्यानमपि कर्तुं शक्नुमः। यदि भवन्तः आज्ञापयन्ति तर्हि भवतां मुख्यवक्तॄणां व्याख्यानम् आदौ करिष्यामः, अनन्तरं तेषां यदा ते सौविध्येन उपस्थिताः भवन्ति तेषां कुर्मः। अस्तु। आचार्याः चमुकुश शास्त्रिणः।
सन्मान्य श्रीनिवास वर्केडी महोदय, अत्र उपस्थिताः अन्ये सर्वे विद्वांसः, परिसरनिदेशकाः, प्राध्यापकाः अपि च प्रियछात्राः, एषः कश्चन महान् अवसरः। भारतदेशे अद्य भारतीयभाषाणां विषये सर्वेषां प्रधानमन्त्रिणम् आरभ्य इतरेषां सर्वेषामपि भारतीयभाषाणां विषये आग्रहः, प्रेम दृश्यते। भाषाणां प्रयोगक्षेत्राणि विविधानि सन्ति। शिक्षा, प्रशासनं, न्यायालयाः, उद्योगक्षेत्रं, वाणिज्यक्षेत्रं, तकनीकी क्षेत्रम् इति एवं प्रकारेण भाषाणां प्रयोगक्षेत्राणि बहूनि सन्ति। लोकव्यवहारतः आरभ्य प्रशासनपर्यन्तं सर्वाणि अपि क्षेत्राणि भाषायाः प्रयोगक्षेत्राणि। एतेषु सर्वेषु अपि भाषाप्रयोगक्षेत्रेषु संस्कृतभाषा व्यवहारे आगच्छेत् इति अस्माकम् अपेक्षा। तर्हि तथा कर्तुम् अस्माभिः विविधयोजनाः, विविधरणनीतयः अथवा कार्यनीतयः अस्माभिः रूपणीयाः, चिन्तनीयाः। तत्र एकः अंशः भवद्भिः विदितः एव, यत् सरलमानकसंस्कृतं प्रयोक्तव्यम् इति। काव्यशिक्षणसमये, काव्याध्ययनसमये, शास्त्राध्ययनसमये अपि च अर्थात् शास्त्रक्षेत्रे, साहित्यक्षेत्रे, प्रौढक्षेत्रे, विद्वत्क्षेत्रे च प्रौढभाषायाः प्रयोगः आवश्यकः, उचितः भवतु नाम। परन्तु लोकव्यवहाराय लोकभाषा, साहित्यभाषा, शास्त्रभाषा इति एतयोर्मध्ये किञ्चित् सोपानात्मकं सरलमानकसंस्कृतम् अस्माभिः निश्चितं। तर्हि तेन सरलमानकसंस्कृतेन व्यवहारः इति एकः विषयः। तद् किञ्चन स्ट्राटेजी, रणनीतिः, कार्यनीतिः। द्वितीयः विषयः, अस्माभिः संस्कृतज्ञैः चिन्तनीयः, इतरे तु वाञ्छन्ति, किमित्युक्ते सर्वभारतीयभाषासु पूर्वम् इदानीमपि स्वल्पमात्रेण यत् समानशब्दावली इति अस्ति, तर्हि सा सर्वभारतीयभाषाणां समानशब्दावली संस्कृतशब्दावली अस्ति। परन्तु गतेषु 30-40 वर्षेषु संस्कृतशब्दानां स्थाने आङ्ग्लशब्दाः अथवा अन्य शब्दानां अभारतीयमूलशब्दानां प्रयोगस्य, व्यवहारस्य प्रयत्नाः दृश्यन्ते। तेन कारणेन किञ्चित् मात्रेण संस्कृतशब्दावली प्रतिशतं न्यूनम् अभवत्। इतः अस्माभिः प्रयत्नेन यदि संस्कृतशब्दानां प्रयोगप्रचुरता आनीयते, तर्हि तेन माध्यमेन संस्कृतं पुनः अल्पांशेन व्यवहारे आगमिष्यति। तन्मार्गेण संस्कृतम् अस्माभिः आनेतव्यम्। यथा यथा भारतीयभाषासु संस्कृतशब्दानां प्रतिशतं
प्रयोगप्रतिशतम् अधिकम् अधिकं भवति, तथा तथा संस्कृतस्य प्रचारः, संस्कृतस्य व्यवहारः अधिकः जातः इति अस्माभिः स्वीकर्तुं शक्यते। तर्हि सः द्वितीयः प्रयत्नः। तदर्थं संस्कृतशब्दाः व्यवहारे आनीयन्ताम् इति कथनेन, संस्कृत इति शब्दप्रयोगेण अपि यदि विवादाः उत्पद्यन्ते तर्हि तादृशविवादानां निवारणाय प्रकारान्तरेण वयं वक्तुं शक्नुमः। उदाहरणार्थम् एतत् सर्वं स्ट्राटेजी रूपेण, नाम कार्यनीतिरूपेण, रणतन्त्ररूपेण अस्माभिः एतत् सर्वं चिन्त्यते। यथा कोर कॉमन वोकैबुलरी अथवा कोर कॉमन वोकैबुलरी इति शब्दप्रयोगः क्रियते। सर्वभारतीय भाषासु कोर वोकैबुलरी अथवा कोर कॉमन वोकैबुलरी पर्सेंटेज अधिकं भवेत् इति अस्माभिः कथ्यते। तत् कोर वोकैबुलरी संस्कृतमूलं भवेत् इत्यपि कथ्यते। कॉमन रूट्स, कॉमन सफिक्सेस, कॉमन प्रिफिक्सेस स्वीकृत्य करणीयम् इति। सर्वभाषाणां कृते कॉमन रूट्स, कॉमन प्रिफिक्सेस, कॉमन सफिक्सेस संस्कृतस्यैव भवति। सो तेन प्रकारेण अस्माभिः एवं कूटनीतिः चिन्तनीया। पुनश्च इदानीं कमिशन फॉर साइंटिफिक एंड टेक्निकल टर्मिनोलॉजी इति अस्ति, भवन्तः जानन्ति। तत् वैज्ञानिक तकनीकी शब्दावली आयोग द्वारा यत् शब्द निर्माणं भवति तत्रापि संस्कृत शब्दाः अधिकाः भवेयुः इति तत्रापि प्रयत्नाः करणीयाः। सो एतादृशेषु बहुषु प्रयत्नेषु अन्यतम प्रयत्नः अनुवादाय इदानीं येषां तन्त्रांशानां निर्माणं प्रचलति, AI बेस्ड, आर्टिफिशियल इंटेलिजेंस बेस्ड टेक्नोलॉजी टूल डेवलपमेंट भवति। इदानीं मार्केट मध्ये 7-8 एतादृश टूल्स उपलब्धाः सन्ति। गूगल ट्रांसलेशन टूल अस्ति, माइक्रोसॉफ्ट बिंग इति ट्रांसलेशन टूल अस्ति, भाषिणी इति टूल अस्ति, उडान इति टूल अस्ति। एवं विविध उपकरणेषु अनुवादिनी इति किंचन विशिष्टं टूल अस्ति। AICTE द्वारा निर्मितं। श्रीमान् बुद्ध चंद्रशेखर महोदयः एतस्य निर्माणं कृतवान्। तत्र इदानीं वयं सर्वे सहयोगं करिष्यामः इति अस्माकं संकल्पः। अनुवादिनी टूल कीदृशम् इति तत् भवन्तः तत् इदानीं तस्य डेमो कुर्यात् बुद्ध महोदयः। प्रकृतं सर्व एतादृश टूल्स् मध्ये, अनुवाद टूल्स् मध्ये मुख्यतया इंग्लिश इंटरमीडिएट लैंग्वेज अस्ति। केवलं न केवलम् अनुवादिनी टूल्स, अन्यत्रापि उदाहरणार्थं केंद्रीय साहित्य अकादमी द्वारा यदा एवं साहित्य कृतीनाम् अनुवादः भवति अथवा अन्यान्य स्थानेषु, इदानीं चिन्तयतु कन्नड पुस्तकस्य ओडिया भाषायाम् अनुवादः करणीयः चेत् बहुधा कन्नडस्य इंग्लिश अनुवादं यत् अस्ति तद् इंग्लिश अनुवादतः ओडिया अनुवादः भवति। अर्थात इंटरमीडिएट लैंग्वेज रूपेण आंग्ल भाषा अस्ति। ट्रांसलेशन टूल्स मध्ये अपि एवमेव अस्ति। प्रकृतम् इंग्लिश इंटरमीडिएट लैंग्वेज रूपेण अस्ति। वयम् इच्छामः संस्कृतम् इंटरमीडिएट लैंग्वेज भवेत् इति। यदि संस्कृतम् इंटरमीडिएट लैंग्वेज भवति, मध्यवर्ती भाषा संस्कृत भाषा भवति, तर्हि अनुवादः सरलः भवति, उत्तमः भवति इति तात्पर्यम्। तदर्थं शब्दाः अपि
अधिकाः भवेयुः। संस्कृतशब्दानां प्रतिशतम् अधिकं करणीयं। पुनश्च मध्यवर्ती भाषा संस्कृतभाषा भवेत्। एते सर्वे अपि संस्कृतस्य प्रचारं कर्तुं, संस्कृतं पुनः व्यवहारे आनेतुं, संस्कृतम् आकर्षकं कर्तुम् एते सर्वे उपायाः, कार्यसाधन उपायाः एते सन्ति। अहं संक्षेपेण एतान् अंशान् भवतां पुरतः उपस्थापितवान्। एतदर्थम् अनुवादिनी ट्रान्स्लेशन् टूल् निमित्तम् अस्माकम् अपेक्षा का इत्युक्ते, इदानीं तत्र सर्वभारतीयभाषासु 22 भारतीयभाषासु अनुवादाः भवेयुः। टेक्स्ट टू टेक्स्ट अनुवादः भवेत्, टेक्स्ट टू स्पीच अनुवादः भवेत्, स्पीच टू टेक्स्ट अनुवादः भवेत्। एतदर्थं AI बेस्ड एतत् ट्रान्स्लेशन् टूल् अस्ति। तत्र आरम्भः अस्माभिः कथं करणीयः इत्युक्ते, संस्कृतवाक्यानां सङ्ग्रहः करणीयः। तेषां संस्कृतवाक्यानां विविध भारतीयभाषासु समान वाक्यानि अस्माभिः दातव्यानि। तदर्थं केन्द्रीय संस्कृत विश्वविद्यालयेन काचित् योजना करिष्यते। तस्याः योजनायाः अनुसारम् एवं अनुवादिनी टूल् द्वारा अस्माभिः सर्वैः तत्र सहयोगः करणीयः। कथं सहयोगः करणीयः इत्युक्ते, इदानीम् अक्षरे, बेङ्गळूरे अक्षरे यत् संस्कृतसम्भाषण प्रतिष्ठानम् अस्ति, तत्र संस्कृतभारती अस्ति, ते अस्मभ्यं व्यवहारवाक्यानि यच्छन्ति। सम्भाषण सन्देशपत्रिकायाम् अद्यावधि बहु लक्षशः वाक्यानि प्रयुक्तानि। ततः ते वाक्यानि संगृह्य एक्सेल शीट मध्ये स्थापयित्वा यच्छन्ति। चिन्तयतु, प्रतिमासं कतिचन सहस्रवाक्यानि दत्तानि। तर्हि वयं सर्वे छात्राः, ज्येष्ठछात्राः, वयं संस्कृतवाक्यानां एक्सेल शीट मध्ये अस्माकं मातृभाषायां तस्य समानार्थकवाक्यानि अस्माकं मातृभाषायां लिखेम। सो तथा संपूर्ण देशे परिसरे, सर्वेषु परिसरेषु सर्वभारतीयभाषाणाम् अत्र छात्राः भवन्ति। न केवलं केन्द्रीय संस्कृत विश्वविद्यालयस्य परिसरेषु, अपि तु अन्य संस्कृत विश्वविद्यालयानामपि परिसरेषु, महाविद्यालयेषु, सम्बद्ध महाविद्यालयेषु छात्राः विविध भाषाभाषिणः भवन्ति। अतः सर्वे छात्राः स्वस्व मातृभाषायां समानार्थकवाक्यानि लिखेयुः। तथा दत्तानि 22 भाषाभिः अस्माभिः संस्कृतवाक्यानाम् अष्टमसूच्याः 22 भाषाभिः अस्माभिः समानार्थकवाक्यानि दत्तानि चेत् तेषां वाक्यानाम् एतत् टूल् मध्ये, अनुवादिनी टूल् मध्ये तस्य इंटग्रेशन, समायोजनं क्रियते। अनन्तरं तस्य उपकरणस्य प्रशिक्षणं क्रियते, ट्रेनिंग क्रियते। क्रमशः 3-6 मासेषु ट्रान्स्लेशन् टूल् डेवलप्मेंट भवति। एवं अस्माभिः कार्यं करणीयमस्ति। विशेषतया छात्रैः लिखितानि वाक्यानि शुद्धानि सन्ति उत न, संस्कृतवाक्यस्य समानवाक्यं मातृभाषायां यत् लिखितं तत् सम्यक् अस्ति उत न इति प्राध्यापकैः
परिशीलनं करणीयं। तदा शुद्धवाक्यं वयं यन्त्रे योजयितुं शक्नुमः। आरम्भे एव शुद्धवाक्यस्य योजनेन यन्त्रं शुद्धं कार्यं करोति। आरम्भे अशुद्धवाक्यं यदि यन्त्रे योजितं भवति, अशुद्धवाक्यैः यन्त्रं कार्यं करोति, तदा पुनः तस्य परिष्कारस्य समयः अधिकः आवश्यकः भवति। तदर्थं प्राध्यापकेषु निवेदनं यत् छात्राणां द्वारा लिखितानि वाक्यानि शुद्धानि यथा भवेयुः तथा किञ्चित् परिशीलनं करणीयम् इति। प्रथमस्तरे संस्कृतवाक्यानाम् एवं भारतीय भाषाभिः वाक्यानि दद्मः। द्वितीयस्तरे भारतीय भाषाणां वाक्यानि संस्कृतेन अनूद्य संस्कृतवाक्यानि दद्याम। तत् अनन्तरस्तरे दद्मः। संस्कृतवाक्यानां भारतीय भाषाभिः अनुवादः सरलः। इतर भाषा वाक्यानां संस्कृतेन अनुवाद समये दोषाः यथा न भवेयुः तथा भाषा शुद्धता दृष्ट्या इतोपि अधिकम् अवलोकनं श्रमः करणीयः भवेत्। तदपि करिष्यामः। एतेन अस्माकमपि अनुवादस्य अभ्यासः भवति, अस्माकमपि भाषा परिष्कारः भवति, अस्माकमपि भाषा परिशुद्धा भवति इति एवं द्विधा अपि लाभः अस्ति। अनुवादिनी ट्रांसलेशन टूल डेवलपमेंट अपि भवति। अस्माकं स्वस्य एकैक छात्रस्य लैंग्वेज डेवलपमेंट भवति, ट्रांसलेशन अभ्यासः भवति। एतेन किं भविष्यति इत्युक्ते अग्रिमवर्षेषु 5 वर्षेषु 10 वर्षेषु भारते भारतीय भाषाणाम् अनुवादकानाम् एक महत् रोजगार एम्प्लॉयमेंट अपॉर्चुनिटी भविष्यति। इदानीमेव भारते 5 लक्षाधिकाः अनुवादकाः अनुवाद जॉब मध्ये सन्ति। इतोपि लक्षशः अनुवादकानां निर्माणं अनुवादकानाम् आवश्यकता भवति। जॉब मार्केट मध्ये ट्रांसलेटर इति अनुवादक इति जॉब अपॉर्चुनिटी महत् अस्ति। मम भाति संस्कृतज्ञानां कृते जॉब अपॉर्चुनिटी दृष्ट्या अनुवाद क्षेत्रम् एकं महत् क्षेत्रम् अपॉर्चुनिटी अवसरः अस्ति। अतः वयं सर्वे अपि अत्र उत्तम अनुवादक रूपेण एक्सपर्टाइज तज्ञतां यदि प्राप्नुमः अस्माकमपि कल्याणं भविष्यति, अस्माकं भविष्यमपि उत्तमं भविष्यति। तथा च संस्कृतस्य अपि प्रचारः भविष्यति। अत्र संस्कृतस्य वर्तमान समये प्रासंगिकतां प्राप्तुं, रिलेवेन्स् प्राप्तुं, यूटिलिटी प्राप्तुं एकः एषः उत्तम अवसरः। एआई टेक्नोलॉजी अपि एतेन वयं ज्ञास्यामः, अनुवाद कौशलमपि प्राप्स्यामः, संस्कृत भाषामपि अग्रे आनेष्यामः, संस्कृतस्य प्रासंगिकतामपि वयं पुनः स्थापयिष्यामः इति एतावत् संक्षेपेण निवेदनं कृत्वा अग्रिम कार्यक्रमाणां कृते अहं समयं कल्पयामि। एतस्मै अवसरं कल्पितवद्भ्यः केन्द्रीय संस्कृत विश्वविद्यालयस्य अधिकारिभ्यः, कुलपति महोदयेभ्यः, भवद्भ्यः सर्वेभ्यः धन्यवादं समर्प्य अहं मम वचनात् विरमामि। धन्यवादाः आचार्यः शास्त्री महोदयाः। संस्कृतात् सर्वाः भारतीयभाषाः
निष्पन्नाः संस्कृतद्वारा भारतीय भाषाणां कथं विकासः सम्भविष्यति एतद्विषये अद्यतनीयाः मुख्यवक्तारः अस्मान् उद्बोधितवन्तः। वयं धन्याः भवतः उद्बोधनम् अस्माकं समेऽपि परिसराः अस्माकं समेऽपि महाविद्यालयाः आदर्शमहाविद्यालयाः तत्रत्याः आचार्याः छात्राः सर्वे भवतः उद्बोधनं श्रुत्वा उपकृताः। एतदर्थं भवन्तः धन्यवादार्हः। भवद्भ्यः कार्तज्ञं निवेद्यते। मन्ये इदानीं डॉक्टर बुद्धचन्द्रशेखर महोदयाः संयुक्ताः सन्ति। एते सूचितवन्तः यत् अहं जैन भवामि इति। अगर हमारे आज के कार्यक्रम के विशिष्टातिथि डॉक्टर बुद्धचंद्र शेखर महोदय अगर हमारी बात सुन रहे हैं, कृपया अनम्यूट करके अपनी उपस्थिति के बारे में हमें बताएं ताकि हम आपके व्याख्यान को सुनने के लिए अनुरोध कर सके। सर नमस्कार। सर बुद्धा सर जुड़ रहे हैं 2 मिनट में सर। कनेक्शन अभी कर रहे हैं गूगल मीट का। 2 मिनट में स्टार्ट करें। जुड़ रहे हैं जी हाँ, ठीक है। अगर अधिक विलंब होगा तो हम नहीं, तब तक प्रश्नोत्तर कराइए। कोई प्रश्न है? जी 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 जी। अभी आप लोगों ने आचार्य चमुकृष्ण शास्त्री महोदय के विशिष्ट व्याख्यान संस्कृत द्वारा भारतीय भाषाणां विकास, यह व्याख्यान आप लोगों ने सुना तो आप लोगों के मन में कई जिज्ञासाएं होगी, शंकाएं होंगी, प्रश्न होंगे। अभी अवसर है, आप समासां शंकानां समाधानार्थं मान्यानां मुख्यवक्तॄणां समक्षं भवतः प्रश्नान् उपस्थापयितुं शक्नुवन्ति। ये केऽपि विद्वांसः अत्र संलग्नाः सन्ति ते कृपया यदि प्रश्नान् कर्तुम् इच्छन्ति कृपया कुर्वन्तु। प्रश्नानां कृते अवसरः अस्ति इदानीं। महोदय, अहमेव शृङ्गेरी परिसरतः पृच्छन्ति। पूर्वम् अहं किञ्चित् अध्यापकानां पक्षतः एकां जिज्ञासाम् उपस्थापयामि। यद्यपि अस्माकम् अध्यापकानां किं कार्यमत्र, येन रूपेण अध्यापकैः कथम् उद्देश्यं तु अवगतं, संस्कृतमपि अनुवादिनी तन्त्रांशे अन्तर्गतं भवेत्, परन्तु मया किं कार्यम् इत्यत्र किमपि भवतः सूचना भवति वा? सर नमस्ते सर। Buddha ji, just a minute. There is a question. I just answer it and then you can make the presentation. See, there will be Vitrahamshaha. Ekam tu Kendriya Samskrita Vishwavidyalayena internship yojana karishyate. Tasya announcement jatam अथवा भविष्यति। तत्र ये इंटर्नशिप स्वीकर्तुम् इच्छन्ति ते तत्र आवेदनं कुर्युः। चितानाम् इंटर्नशिप रूपेण कार्यं भवेत्। तद् अतिरिक्त रूपेण अपि इदानीम् इंटर्न्स् अपि यदि छात्राः प्रति परिसरं केचन छात्राः तत्र प्रविशन्ति, ते तत्र अनुवादिनी वेबसाइट मध्ये तत्र काचित् व्यवस्था क्रियते। तत्र जनाः तत्र कार्यं कुर्वन्ति। वेबसाइट मध्ये संस्कृतवाक्यानि भवन्ति, तेषां छात्रः स्वमातृभाषया समानार्थकवाक्यानि लिखेत्। तद् अध्यापकः परिष्कृत्य रिव्यू कृत्वा ओके करोति, तदा तानि वाक्यानि यन्त्रे योज्यन्ते इति अहम् अवगच्छामि। परन्तु एतद् विषये
कुलपतिमहोदयः ममापेक्षया अधिकं जानन्ति एतस्मिन् क्षेत्रे एव ते 5-6 वर्षाणि कार्यं कृतवन्तः वस्तुतः बुद्धचन्द्रशेखर एंड श्रीनिवास वर्केडिजी मिलित्वा योजनायाः क्रियान्वयनस्य मार्गदर्शनं कुर्युः तदतिरिच्य इंटर्नशिप एकमासं मासद्वयं भवति मम अपेक्षा एषा अस्ति एतद् आवर्षं एतत् कार्यं करणीयं भवेत् अथवा एटलीस्ट नेक्स्ट षण्मासपर्यन्तम् एतत् कार्यं करणीयं भवेत् प्रत्येकं परिसरे एतस्मिन् कार्ये ये छात्राः उत्सुकाः सन्ति तेषु एतदर्थं के योग्याः इति परिसरस्य निदेशकः अथवा प्रतिपरिसरम् एतत् कार्यार्थम् एकः यदि इन्चार्ज् भवति अथवा द्वित्राणाम् अध्यापकानां कश्चन गणः निर्मीयते तर्हि प्रतिदिनं के छात्राः एतस्यां योजनायां कार्यं कुर्युः इति निश्चित्य यदि ते छात्राः प्रतिदिनं सायंकाले 1 घण्टां यावत् तत्र कंप्यूटर प्रकोष्ठे उपविश्य एतस्य वाक्यानां समानार्थक वाक्यानि लिखन्ति तत् प्रतिदिनम् एतत् कार्यं भवति चेत् वयम् अग्रिम षण्मासाभ्यन्तरे कतिचन लक्षवाक्यानि 22 भारतीय भाषासु लिखित्वा दद्मः तर्हि तेषाम् अत्र योजनेन तस्य पुनश्च एतदपि कार्यं करणीयं भवति टूल कृते एक्सेस् दीयते परिसरेभ्यः परिसर छात्राणाम् अध्यापकानां कृते अनुवादं कृत्वा एकभाषया अन्य एकभाषातः अन्यभाषया अनुवादं कृत्वा तत्रैव एडिटिंग टूल भवति तदुपयुज्य एडिटिंग करणीयं तदा टूल डेवलपमेंट भवति सो तादृश कार्याणि अपि करणीयानि तद् इतोपि अधिकं यदा बुद्धजी इदानीं निवेदनं करोति प्रेजेंटेशन् करोति तदा अन्ये सर्वे अवगन्तुं शक्नुवन्ति तदनन्तरं प्रत्यक्षतः किं करणीयं कथं योजना करणीया इति श्रीमान् वर्केडी महोदयः मम अपेक्षया अधिकं वक्तुं शक्नोति मम अपेक्षा तु एतावदस्ति यत् सर्वेषु परिसरेषु सर्वे अध्यापकाः सर्वे छात्राः च अग्रिम एतस्मिन् शैक्षिकवर्षे आवर्षम् अनुवादिनी टूल डेवलपमेंट मध्ये सहभागं कुर्युः सहयोगं कुर्युः तेन वयं सर्वे संस्कृत छात्राः संस्कृत प्राध्यापकाः अत्र पार्टिसिपेट कुर्मः सहभागं कुर्मः तर्हि वयं संस्कृत सेंटर्ड संस्कृत आधारित अनुवादिनी तंत्रांश निर्माणं कृत्वा भारतदेशस्य भाषा समस्यानां कृते वयं संस्कृते उत्तरं दातुं शक्नुमः तादृशं महत् कार्यं केंद्रीय संस्कृत विश्वविद्यालयेन कृत्वा भारतदेशाय भारत भाषा समस्यायाः कृते संस्कृतेन उत्तरं दातव्यम् इति तावदेव निवेद्य समापयामि बुद्धजी धन्यवादाः अखिल भारतीय तकनीकी शिक्षा परिषद के मुख्य समन्वय अधिकारी डॉक्टर बुद्धचंद्र महोदय अभी उपस्थित हो गए हैं हम केंद्रीय संस्कृत विश्वविद्यालय की ओर से आपका हार्दिक स्वागत एवं अभिनंदन करते हैं आपका व्याख्यान हम लोग अभी सुनेंगे अनुवादिनी तंत्रांश परिचय विषये एतेषां व्याख्यानं भवति अनन्तरं एतयोः द्वयोः व्याख्यानयोः प्रसंगे ये प्रश्नाः भविष्यन्ति परिसरेभ्यः तेषां प्रश्नानां समाधानमपि एते आचार्याः करिष्यन्ति इदानीं साक्षात् निवेद्यन्ते डॉक्टर बुद्धचंद्र शेखर महोदयाः ते कृपया स्वव्याख्यानं प्रस्तुवन्तु।
Dr. Buddha Chandra Shekhar Mahodaya. Yeah, sir. Namaste to all. First of all, my apologies. I got stuck in another meeting, so joined little late. I would like to thank heartfully to Chammu Krishna Sastri ji and Varkade ji for giving this opportunity. As you know, there are a lot of translation tools in India as well as across the world. But most of the translation tools use English as a base language to translate. But as we developed the in-house make in India, our Bharat ka product है, तो इसमें हमारा सोच ये है कि our thought process is to create a tool which has Sanskrit as a base translation. I mean, there are a lot of technical advantages because, functionally you are experts in Sanskrit, so I don't want to get into it. But technically the advantage what we get is, let's say there is a big word in 10 lines of sentence in other languages that can be equated to a shorter word in Sanskrit. So what happens, the overall language processing will increase. And second thing is, Indian languages are more context based and interrelated. So when you speak a sentence, right, that sentence has so many correlations in between them, which is not true in other languages, including English, because those are called plain languages. But Indian languages are interrelated languages, and most of the languages are derived from Sanskrit. So what happens if I start working on the Sanskrit-based compiler? Then it's very easy for the other languages to be get interpreted and get translated in a most efficient way. So let's say example, there is 100 pages of book, which basically taking let's say 10 minutes to translate, with the existing English based compilers and translators. So it takes only 2 minutes or less than 2 minutes, if we use the Sanskrit based. And second thing is, preserving and taking Sanskrit forward is also one of the high priority for government of India. And Chammu Krishna Sastri ji and they all, such a very big personalities, they all are working across the country, to preserve and take our Sanskrit language forward. So as I'm not a Sanskrit specialist, so I will show you this from a technology point of view so that you will understand and you will feel so proud that, this is our own tool. And second thing, we already started collecting some sentences and started training our model, and model started giving some results also. So I will just try to demonstrate that in a few minutes. I will share my screen. I will answer all the questions once I finish my demonstration. Are you able to see my screen? Not yet. Yes, it's coming. Okay. It's coming. Yes. So this is the beautiful and very easy website. So all you need to do is just go to Google and type Anuvadini. Okay, so I will just do it for you. Once you type it, Anuvadini. Okay, once you type Anuvadini, the first link you will see, anuvadini.act-india.org. Click on it. So the minute you click on it, you see one beautiful portal with Honorable Prime Minister ji. And if you come down, you have a lot of tools available. Okay, these are various tools we built. I will show you the first tool is called Chutki. Okay, so Chutki is nothing but a instant document translation tool. Are you able to hear me? Hello? Hello? Yes. We are Okay. hearing you. We are listening. to you. So let's say I want to write a document in English, but I want that in let's say in Telugu example. Okay, so I will show you the Telugu version. Telugu. So I will write in English and see what happens. Do you see it? Yes, sir. So instant translation, I mean, you don't need to do anything. So now I will show you, where we embedded the Sanskritization, of the Sanskrit compiler. Let's say, what is date, right? Date in Telugu is called Karjuram. That's a fruit.
But now I will say, see how we correlated this using Sanskrit. Date of August. Do you see it? This is the fundamental difference between the English-based compiler and Sanskrit-based compiler, because it understands the context. It takes the forward word and backward word, and it correlates and it translates, and in a very super fast mode. So let's say I'm interested to add an image. I will just add a table first. I will add a small table 3 by 3. Do you see the table here, right? So if I write anything inside this table, instead of this, I want to write it using a keyboard, I can do it. I mean, let's say, I can write it in English, or let's say, I'm interested to write it in Hindi, but I don't know how to write it in Hindi. So all I do is, when I write like this, any language. So now you can simply copy this and you can paste it anywhere. So I'm just pasting this inside this particular thing. So do you see immediate instant translation of everything will happen in this manner? So let's say now you said I don't want to type, I want to speak. You can speak. Example, I will just go to Telugu. I'm just resetting this. Select Telugu. Speak to translate. నా పేరు బుద్ధా చంద్రశేఖర్, నేను న్యూఢిల్లీలో ఉంటాను. So when you speak, everything will get typed. You don't need to type also. Okay, and you can copy and paste that anywhere you want. That's the beauty of this. Okay, now let's say you want to add an image. Okay, so simply you will select an image, or you can select any image from online by clicking on the link, or you can select any image. I'm just selecting this particular logo. I don't know what logo it is, but do you see that entire, including the including the image, everything is ready. If you have a special character, you can add a special character. You can make it bold, you can make it italic, you can do superscript, subscript, alignment, everything is there. Example, this you want to make it center aligned. All you need to do is just go to align and align center. Okay, like this. So you got my point. Are you clear on this? Yes, sir. Okay, now, but you created this in Telugu, but you want Assami document out of it. Okay, so see what happens now in Assami. Hello. Do you see everything changed to Assami? Yes. See, now everything changed to Bengali. Now I will put it in Gujarati. I mean, if you see here, right, everything changed to Gujarati. Sir, exactly we are unable to see that to be in sense. Sir, the changes are not being seen on the screen, I think. Oh, I see. 1 second. I will just reshare the screen. Just give me a minute. Entire window. Are you able to see my screen now? Yes, sir. Yes. If I put it in, see the same document, but if you want, I can do it again so that you can understand. See, I removed everything and this side also it became empty, right? Now I will simply write it in English. Do you see it, right? In Hindi, instant translation. If you want the same thing in Assami, this is in Assami. If you want this in Bengali, this is in Bengali. If you want this in Gujarati, this is in Gujarati. If you want this in Hindi, Hindi to Hindi. This is in Kannada. This is in Malayalam. This is in Marathi. This is in Odia. I mean, you name it, any language, we will have Tamil, Telugu, Urdu, Arabic, Chinese, French. Let's say you want this in German, so everything is in German. So we have all those ingredients, everything is ready. So example, you want Spanish, this is in Spanish.
And all you need to do is you can just simply click on this download translated text as a Word. You will get this entire file as it is, and you can download it as a Word file, or you can save it as a PDF. So the instant creation, see this, for this instant creation, we need a lot of Sanskrit based words. So example, I will show you one more so that you can understand. We created something called Bhashadan. Okay, so here, anyone can contribute the words or language collection. Example, if you are interested to donate, contribute on the Sanskrit side, so you can click on Sanskrit, and let's say here there is a sentence in Sanskrit. I mean, my apologies, I can't read Sanskrit. So what all? Let's say this sentence. So I want to add this sentence into any other language I know. So I will simply go here. I will say, I'm interested to translate this Sanskrit sentence into Telugu. I can simply select a virtual keyboard and I can speak. Example, I'm just putting again in the meeting. Na peru Buddha Chandrasekhar. So you speak, it will come, you will simply copy and you will go back and the equivalent of this sentence, you will put it here and you will write your name and submit. That's it. But what we want help from you is, because if you see here, right, in Bhashadan, we have very few sentences of Sanskrit. But as I already mentioned earlier, we want to create the Sanskrit as an intermediate language for translation. So here you see, few thousands, when you refresh, every time you will see a new Sanskrit sentences. So what we want is, we want this Sanskrit sentences. At the same time, we have a couple of books. We want you to write those books into, Sanskrit. So that what happens, our large learning model will take all those books and get trained very fast. Example, what we did for Press Information Bureau is that they have given 17 gigabytes of data, of various press releases. So we started training our tool so that the tool will understand all this. And this is not only limited to the textual translation. It has a lot of video based translation. It has a speech to speech translation. If you already have a document, you can translate that using that document using this online document translation online editor. We have a voice based multilingual form filling. If you have a YouTube video, then then it basically translates that YouTube video into multiple languages. Example, here Honorable Prime Minister is speaking in and our tool has a capability of translating that into Gujarati and stitch that entire thing back to the YouTube video. So like example, Tamil or Telugu, all languages. So this tool not only for the textual based, it has a textual based, it has a audio based, and it has a video based also. So when I say audio based, you can speak up to 45 minutes continuously. On the online way, we have created a voice wrapper which basically helps you to do all that. So sometimes, whenever possible, if you can contribute anything on the voice base also, you please give it to us. But the initial thought process is to take help from you on the Bhashadan. All you do is, go to the Anuvadini website, and if you go down, you will see something called Bhashadan below. Click on it, and the first category itself says Sanskrit. You will click on Sanskrit. You will see a lot of Sanskrit based words. Either you can add one more new Sanskrit based word, or you can add an equivalent of this Sanskrit based word in any other Indian languages. So this is what we would like to demonstrate. There are a lot of other things, but I don't want to confuse you. I want to make sure we will work focusedly and try to contribute more towards giving more sentences to the system. And I will just quickly demonstrate one last thing. Let's say you have a 10-50 pages document. You want to translate. I'm just taking English. English too. I'm taking it in Hindi. So I will upload a test document.
So example, this document is in English, and you can select the document and click on translation to translate it to Hindi. So what happens, exactly like a Xerox copy, you will get it. So, but as I mentioned earlier, as of now, we are using English as a base or intermediate language, which we would like to replace with Sanskrit. That's where we are working, and we need your help. And I really appreciate all of your time. And if you see this, right, so exactly like a Xerox copy is what you will see. So this is the document, it got translated instantly. This is the English version. So you can translate this using any language. So this is the way this entire thing works. So if you have any questions or concerns, feel free to ask me. And I would like to thank Vice Chancellor sir for giving this wonderful opportunity. And I think it is not only as a Sanskrit student, but as an Indian, I think it is our responsibility to preserve as well as take our language, Sanskrit, towards to the next level, and showcase this entire world, saying that with less memory, we can the Sanskrit has a capability of creating wonders, so that let all of their compilers will move from English to Sanskrit. So I if you have any questions or concerns, feel free to ask. Hello. इदानीं प्रश्नाः भवन्तु। व्याख्यानद्वयम् इदानीम् अवसितम्। इदानीं परिसरे ये आचार्याः, छात्राः ये केपि अत्र संयुक्ताः सन्ति, तेषां मनसि ये केपि प्रश्नाः सन्ति ते इदानीम् उपस्थापयितुं शक्नुवन्ति। Yeah, and sir, I request you to ask a question in either in English or Hindi, or maybe I know Kannada little. आप प्रश्न जो है हिंदी और अंग्रेजी में करें, ताकि व्याख्याता जी को अगला ठीक से उत्तर देने में उनको सुविधा हो। Namaste, sir. Namaste. I'm Yogesh Pandya from Karnavati, Gujarat. Regarding your lecture, I have a question that is there any role of ChatGPT to make it more accessible or to make it more stressless, this work? I mean, see, ChatGPT is a generative AI. Okay, so basically what we are trying to do is, see, ChatGPT CEO challenged, if you remember. He said, you people can't create another ChatGPT in India, right? I mean, because of various reasons. It is not only because of the technology, it is because of the infrastructure capabilities. See, you need a A100 and H100 missions, which is very, very expensive. And this ChatGPT is, alone taking 7 lakh liters of water on a daily basis. And not only that, it consumes more than 6 crore rupees on a daily basis. So imagine how much they are spending. So that's the reason, there is a possibility, not a possibility, what he was talking about. But our thought process is very simple. Our thought process is to make sure any Indian from any corner, hook of the corner of the country, they speak in Indian language, and with very less consumption. Because see, he is keep on pointing about the consumption only. Because writing code is easy, but but running that code on a best efficient mission is what the challenge is all about. So here we are trying to make Sanskrit as a base language, so that what happens with the 1/10 or 1/100th of the cost of ChatGPT, we will try to make our own engine and run it, so that we will successfully fulfill our requirement. As I said, this is not only a translation of a text like ChatGPT. We have voice translation, we have a video translation, we have a one-to-one, instant translation of various users' data. We have, YouTube video direct one-to-one translation. We have a lot of other tools, which we are creating internally. But having said that, the thought process is Buddhaji, you concentrate on more on translation. ChatGPT, time कम है, इसलिए दूसरे विषय पे. Sir,
So basically the entire custom data sets what we are trying to create, that data sets we want to create and keep the Sanskrit as a base language. So that's where we are basically more focusing and trying to create our own custom large learning models. Yeah, any other questions, sir? Hello. Yeah, thank you, Yogesh. यदि अन्ये प्रश्नाः सन्ति केषाञ्चित् कृपया उपस्थापयन्तु यदि अन्येषां प्रश्नाः सर जयपुर परिसर से मैं विजय कुमार गांधी बोल रहा हूँ। सर सुन पा रहे हैं? हाँ जी, हाँ जी। हाँ सर मेरा सीधा सा प्रश्न है, अभी पूर्व पक्ष भाग में सिद्धांत भाग जो आदरणीय शास्त्री जी ने समझाया हमको उसे स्पष्ट है, हम आपने उसका प्रायोगिक पक्ष हमको अभी प्रस्तुतिकरण के द्वारा बताया। अभी हमें लक्ष्य रूप में जो मिलने वाला है कार्य है, अनुवादी का जो है सॉफ्टवेयर, उस पर हमको कुछ टेक्स्ट मिलेगा, उसको हमें अनुवाद करना पड़ेगा। आपने जो दिखाया हमको ये उसका उत्तर भाग है जहां पर अभी संस्कृत नहीं है, मतलब संस्कृत को यहाँ पर लाने के लिए हमें कार्य करना है। करेक्ट जी, करेक्ट। तो इसमें अभी हम वो देखना चाहते हैं सर कि जिस प्लेटफॉर्म पे हमको काम करना है, जैसे शास्त्री जी ने हमको बताया कि आपको एक्सेल के कुछ शीट्स मिलेगी, उस पे ऑलरेडी भारतीय भाषाओं में कुछ टेक्स्ट होगा, उसको आपको संस्कृत में टेक्स्ट को ट्रांसलेट करना है, वहीं पे सेव करना है। तो वो जो है ना, वो डाटा हमको किस मोड से मिलेगा और हमें वो डाटा किस मोड पर वापस इनपुट करना है वहां पर, उसके विषय में थोड़ा जानना चाहिए। श्योर सर देखिए, अभी ये पूरा लर्निंग मॉडल्स क्या होता कि दे इफ यू गिव अ डॉक्यूमेंट राइट, इट द इंजन ऑटोमेटिकली गेट्स ट्रेन्ड। तो इसलिए हम क्या करेंगे साहब, आपको अलग अलग लैंग्वेजेस में डॉक्यूमेंट्स भेज देंगे। समझिए आप हिंदी भाषा वाली हो, हिंदी से आप संस्कृत करना चाहते हो, तो हम लोग कुछ पुस्तक आपको ऑफलाइन पे भेजेंगे। पहले आप उसको आप खुद संस्कृत में पूरा टाइप करके हमें वापस दे देंगे। हम क्या करेंगे, वो पूरा पुस्तक लेके इंजन को देंगे कि देखो ये अभी संस्कृत का ये है एक पुस्तक, इसको आप पूरा सीख लीजिए। तो ये इंजन क्या करेगा, वो सीख लेगा एक बार। ऐसा कंटिन्यूस प्रोसेस चलते रहेगा। उसमें कौन सा कीवर्ड से, कौन सा कॉमन लाइन से, कौन सा कॉमन सेंटेंसेस है, ग्रामेटिकली कैसा चल रहा है, ये रिलेशन कैसा बिल्ड हो रहा है, इसमें ये पूरा वो पकड़ लेगा। समझिए ऐसा डॉक्यूमेंट्स हम लोग 1000 डॉक्यूमेंट्स अलग अलग लोग को दिए, एक एक डॉक्यूमेंट 500 पेज का है, आई मीन एक एक पुस्तक। तो ये पुस्तक पूरा आप ये संस्कृत में करके हमें देंगे। दूसरा सब अलग अलग हम लोग एक डिक्शनरी भी बनाना चाहते हैं इसके ऊपर, ताकि समझिए एक कोई शब्द हॉस्पिटल, एग्जाम्पल हॉस्पिटल को संस्कृत में क्या बोलते, तो तेलुगु में क्या बोलेंगे। तो ऐसा करके आपको इंग्लिश में हम लोग दे देंगे कि ये शब्द है, ये अभी आप इसको ट्रांसलेट करके हमें संस्कृत में दीजिए। कोई तेलुगु पता चला तो वो तेलुगु में दे देंगे, कोई तमिल है तो तमिल में दे देंगे। ऐसा करके वो भी भर के देंगे। इससे फायदा क्या होगा कि कुछ शब्द के लिए they may have more than 1 or 2 meanings, तो उसमें वो पूरा आ जाएंगे। then based on the context we will teach the tool which one to pick। तो ये पूरा सर, ये पूरा करने के लिए आप लोगों का मदद चाहिए। इट्स अ वेरी वैलिड क्वेश्चन, आई होप एवरीवन अंडरस्टूड। सो वी विल गिव few documents to you offline, and you will take the document and you will translate, you will type it in Sanskrit and send it back to us, and that will get pushed to the mission for the training purpose. And similarly a small Excel sheet on the बुद्ध जी ऐसा है, देखिए ये अन्य भाषा से, मान लीजिए हिंदी, तेलुगु इत्यादि अन्य भाषा से संस्कृत में अनुवाद करने में ज्यादा समय लगेगा, क्योंकि वो भाषा शुद्धता का प्रश्न आएगा। लेकिन संस्कृत टेक्स्ट को अपनी अपनी मातृभाषा में अनुवाद करना सरल होगा। तो आप अगर लाखों वाक्य संस्कृत में देंगे, उसका ये छात्र अध्यापक सब मिलके अपनी अपनी भाषा में अनुवाद करके देंगे, उससे हमारा काम होगा या नहीं? दोनों करना पड़ेगा सर, क्योंकि एक तो ये छोटा छोटा सेंटेंसेस है,
हाँ, दूसरा सर पैराग्राफ्स, क्योंकि हाँ पैराग्राफ भी हमें चाहिए सर, ताकि हाँ। मिशन को जब सिखाएंगे वो न्यूरल नेटवर्क को ऐसा पहले सिखा देंगे कि देखो आपको पैराग्राफ, पूरा पैराग्राफ मिलेगा, आप इसको चेंज कैसा करेंगे, ये कैसा इंटर रिलेट करेंगे, एक पैराग्राफ से दूसरा पैराग्राफ का क्या रिलेशन है। तो सर सेंटेंसेस में क्या होगा सर, वो सीधा सीधा वो रिलेशन ठीक है, बाइंड नहीं कर ठीक सकते। है। बट आई एम नॉट सेइंग वी विल गिव थाउजेंड्स ऑफ बुक्स, बट ओके, कुछ ओके, बुक्स ओके। संस्कृत पैराग्राफ का अन्य भाषा में अनुवाद करना, इससे हमारा वैसा वर्षा वैसा वैसा भी हो मिशन जाए ट्रेनिंग हो सकता है। सर होगा सर, बट कुछ हाँ जी फर्स्ट स्टेज में सर। संस्कृत पैराग्राफ का और संस्कृत वाक्यों का 22 भाषाओं में अनुवाद करना, ये पहले लाखों वाक्यों का या लाखों पैराग्राफ का करना, बाद में सेकंड स्टेज में सर अन्य भाषा का संस्कृत में अनुवाद करना, सर ऐसा करेंगे तो डेफिनेटली सर, नो प्रॉब्लम सर, वी कैन डू लाइक दैट आल्सो सर। जी। सर एक मेरा सुझाव हो सकता है ये कि आपकी साइड से जो भी डॉक्यूमेंट हमको मिलेगा वो स्कैन, आपने बताया कि हम आपको टेक्स्ट को स्कैन करके देंगे, मतलब जेपी फॉर्मेट में या पीडीएफ में आएगा। अभी उसका ओसीआर हमें ही करना होगा या आपकी साइड से होके नहीं, आएगा? हम लोग वर्ड डॉक्यूमेंट और वर्ड सेंटेंस भेजेंगे, सो आपको कुछ नहीं करना पड़ेगा। उसी का पैराग्राफ समझिए, सब एक पैराग्राफ आपके पास आ गया, आप उसी पैराग्राफ को नीचे संस्कृत में टाइप करके भेज देंगे बस। आपको समझिए हम लोग ने 10 सेंटेंसेस दे दिया ये भाषा दान में, आप वो 10 सेंटेंसेस देख के उधर वो आप दूसरा लैंग्वेज में उसका इक्विवेलेंट क्या है उधर टाइप करके हमको सबमिट कर देंगे आप। जी सर, धन्यवाद सर, अभी स्पष्ट हो गया। थैंक यू सर। थैंक यू। Thank you very much, sir, for your presentation. Now, I request Professor Warkhedi, sir, the Vice Chancellor of the University, Central Sanskrit University, to address us and suggest regarding the presentation presented by special guest and chief guest. Sir. यदि किसी का और कोई सवाल है, प्रश्न है, कोई जिज्ञासा है तो इस रिगार्डिंग पूछ सकते हैं। माननीय कुलपति महोदय कुछ अर्जेंट कॉल पे हैं, तब तक सर्वेभ्यः प्रणामः। अत्र सर्वपरिसराणां सदस्याः अस्माकं छात्रसहिताः उपविष्टाः सन्ति। एतादृशे विशिष्टे कार्यक्रमे अस्मान् उद्दिश्य बोधितवन्तः पद्मश्री जम्मूकट्टशास्त्री महाभागाः, अध्यक्षाः भारतीयभाषासमितेः, एवं अखिल भारतीय तकनीकी परिषदः विशिष्ट वैज्ञानिकाः श्री डॉक्टर बुद्धा चंद्रशेखर महाभागाः, अस्माकं विश्वविद्यालयस्य शैक्षिकवृत्तस्य अधिष्ठातृ महाभागाः, अन्ये सुहृदाः। संस्कृत रक्षायै, संस्कृत विस्ताराय प्रवृत्तानाम् अस्माकं काले काले केचन अवसराः प्राप्यन्ते। भवन्तः जानन्ति, बहु कालात् पूर्वं यदा च ग्रन्थानां लेखनावसरः प्राप्तः, केचन ग्रन्थाः लिखिताः, केचन न लिखिताः, अलिखिताः नष्टाः। ततः पश्चात् मुद्रणयुगः आगतः। मुद्रणयुगे ये ग्रन्थाः मुद्रिताः ते रक्षिताः, ये न मुद्रिताः ते नष्टाः। तदनन्तरं सङ्गणकयुगः आगतः।
अस्माकं ज्ञानं सङ्गणके रक्षणीयं, यद् रक्षितं तद् रक्षितं, यद् न रक्षितं तद् अरक्षितम्। अधुना इन्फॉर्मेशन टेक्नोलॉजी नॉलेज युगः आगतः, अर्थात् इतः परं सर्वमपि ज्ञानं साङ्गणिकं जातं। या भाषा सङ्गणके सङ्गणकीय व्यवस्थायां स्थानं प्राप्नोति, यस्याः भाषायाः ज्ञानं सङ्गणकीय व्यवस्थायां जीवनं प्राप्नोति, सा एव भाषा तदेव ज्ञानं रक्षितं भवति, अन्य सर्वं नष्टप्रायं भवति। अतः संस्कृतभाषायां यदि अस्माकम् आदरः, संस्कृतभाषायाः रक्षणे अस्माकं जीवनं समर्पितं, संस्कृतविश्वविद्यालयस्य कार्यं, संस्कृतविश्वविद्यालयानां महाविद्यालयानां च आदिमं कार्यं इंटरनेट टेक्नोलॉजी अथवा इंफॉर्मेशन टेक्नोलॉजी अथवा नॉलेज टेक्नोलॉजी इत्यत्र अस्माकं भागग्रहणम् आवश्यकम्। अयं कालः समायातः। ये जो काल प्राप्त हुआ है, इस काल में यदि हम इस संघर्ष के साथ हम जुड़े नहीं रहेंगे तो टेक्नोलॉजी तो अवेलेबल है, टेक्नोलॉजी तावत् चलति, कार्यं भवति, परन्तु तत्र अस्माकं भागीदारी नास्ति चेत् अस्माकमेव दोषः, अस्माकमेव नाशः। अतः केन्द्रीय संस्कृत विश्वविद्यालयस्य आद्यकर्तव्येषु इदमपि एकं मुख्यं कार्यं योजनारूपेण अस्माभिः स्वीक्रियते। अत्र केवलं सहस्रशः न लक्षशः जनानां सहयोगः अपेक्षते। अतः केन्द्रीय संस्कृत विश्वविद्यालयस्य परिसराणां महाविद्यालयानां ये छात्राः, ये च आचार्याः, ते सर्वे सम्भूय अस्मिन् कर्मणि योगदानं दद्युः इति धिया एष कार्यक्रमः आयोजितः। यथा श्रीमद्भिः चमुकृष्णशास्त्री महाभागैः आशयः प्रकटितः, भारतीय भाषाणां परस्पर संयोजने अस्माकं देशस्य प्रधानमन्त्रिणां महान् आग्रहः वर्तते। तमिळु भाषा भवतु, हिंदी भाषा भवतु, एताः सर्वाः भाषाः भारतीय भाषाः, संस्कृतोपजीविताः, संस्कृतेन संलग्नाः। संस्कृतं सूत्रमिव अस्ति। यदि सूत्रमस्ति चेत् सूत्रमस्ति इति कथनमात्रेण किमपि प्रयोजनं नास्ति। सूत्रं कथं भवति इति अस्माभिः टेक्नोलॉजी माध्यमेन दर्शयितुम् अवसरः प्राप्तः। बुद्धचन्द्रशेखर महाभागेन तादृशतन्त्रज्ञानं निर्मितं, कदाचित् वैदेशिकाः अपि इदानीं तत्र एतस्मिन् एतादृशतन्त्रज्ञानं न प्राप्नुवन्ति। इस तरह के टेक्नोलॉजी विदेशों में भी उपलब्ध नहीं, ऐसे टेक्नोलॉजी हमारे सामने श्री बुद्धचंद्र ने दिया है। खास करके बहुत सारे टेक्नोलॉजी अवेलेबल होंगे, लेकिन वह टेक्नोलॉजी हमारे तक, मतलब संस्कृत के लोगों के लिए उपलब्ध नहीं होंगे। भारत सरकार के विशेष आस्था के कारण से भारतीय भाषाओं के बीच में अनुवाद करने के लिए यह टेक्नोलॉजी का उपलब्धि की गई है। उसमें संस्कृत का प्रवेश यदि नहीं होगा, माननीय शिक्षा मंत्री धर्मेंद्र प्रधान जी हमेशा कहते हैं कि संस्कृत विश्वविद्यालयों को इतना दान अनुदान व्यवस्था की है, इसके बावजूद यदि संस्कृत विश्वविद्यालयों के द्वारा एक कार्य, महान कार्य जो लोग भी देख सके, ऐसा कार्य नहीं हम कर पाएंगे तो हमारा महत्व क्या होगा। तो आज यथा शास्त्री महाभागैः उक्तं स एव आशयः ममापि। तन्त्रज्ञानं सिद्धमस्ति, परन्तु अस्माभिः तत्र भागग्रहणं कर्तव्यम्। अत्र अन्यान्य भाषासु अनुवादेपि संस्कृतं मध्ये भवेत् सूत्ररूपेण। साक्षात् संस्कृतेपि यदि कोई टेक्स्ट हिंदी में लिखा है तो हमें 1 मिनट में यदि संस्कृत में अनुवाद चाहिए, हो जाएगा, तब टेक्नोलॉजी रेडी है। उसके लिए कुछ डाटा प्रिपरेशन जो करना है वो हमारे छात्रों के द्वारा करवाना है, अध्यापकों को करना है। यदि करेंगे, शायद आने वाले 6 महीने या 1 साल तक हम निरंतर प्रयास करके हमारा योगदान रहेगा, तब शायद ये पूर्ण रूप से विकसित होकर ये टेक्नोलॉजी हमारे सामने आएगा, हमारा नाम होगा, संस्कृत का नाम होगा, और केवल संस्कृत विश्वविद्यालयानां सर्वेषां महाविद्यालयानां तत्र महत् योगदानं भवति। तेन आहत्य भाषाणां विकासः, संस्कृतस्यापि विकासः, एतदर्थम् अस्माभिः प्रयासरतैः भाव्यं। महान् समयः गतः। यथा बुद्धचन्द्रशेखर महाभागेन उक्तं, तेन तन्त्रज्ञानं दत्तं,
मन्त्रालयपक्षतः शिक्षामन्त्रालयपक्षतः यत्किमपि करणीयं तद्विषये श्रीमद्भिः चमुकृष्णशास्त्रिभिः सहयोगः दीयते। अस्माभिः किं करणीयम्, अस्माकं कार्यं करणीयं। तदर्थं केन्द्रीय संस्कृत विश्वविद्यालय द्वारा छात्राणां कृते इंटर्नशिप, अध्यापकानां कृते योजनाः दीयन्ते। अतः कृपया अस्माकं यत्र डेटा प्रिपरेशन् कृते भवन्तः योजनां कुर्वन्तु स्वस्वभाषया, अर्थात् कन्नड संस्कृत, तमिळु संस्कृतम् एवं परस्पर भाषाद्वयेषु यदि भवन्तः भाषाद्वये अथवा भाषात्रये वा सम्भूय यदि डाटा प्रिपरेशन् प्रोजेक्ट् स्वीक्रियते चेत् केन्द्रीय संस्कृत विश्वविद्यालय द्वारा प्रस्तावं प्रेषयन्तु, वयं धनं यच्छामः, तद्वारा भवन्तः कर्तुं शक्नुवन्ति। छात्राः इंटर्नशिप द्वारा ट्रेनिंग प्राप्य तत्र स्वयं योगदानं कर्तुं शक्नुवन्ति। प्रायशः अग्रिमवर्षद्वयेन एतत् एम्प्लॉयमेंट जनरेशन इति दृष्ट्यापि एतत् द्रष्टुं शक्यते। तेन यान्त्रिक अनुवादः यदा प्राप्यते तस्य विनियोगमपि वयं कर्तुं शक्नुमः। अन्येपि एतस्य विनियोगं कुर्वन्ति, तेन संस्कृतस्य विकासः जायते। अतः भवतां सर्वेषां सहयोगं सम्प्रार्थ्य एतद्विषये अधिकविषयान् काले काले वयं सूचयामः। योजनाः इदानीं योजनानां स्कीम् पोर्टल् ओपन् अस्ति, तत्र एकेपि कर्तुम् इच्छन्ति तद् योजनां प्रेषयन्तु, अथवा इंटर्नशिप इतः परम् अस्माभिः उद्घोष्यते तत्र भागं ग्रहीतुं छात्रान् प्रेरयन्तु, अथवा अस्माकं विश्वविद्यालयस्य सहज इंटर्नशिप कार्यक्रमाः ये सन्ति आगामि सत्रात् तेषु छात्राः स्वयं योक्तव्याः, योजनीयाः। एतदर्थं निदेशकाः, आचार्याः, प्राचार्याश्च मया प्रार्थ्यन्ते, छात्राश्च अत्र प्रेरिताः भवन्तु। इस टेक्नोलॉजी के आपके काल में जो टेक्नोलॉजी हो रहा है, इस टेक्नोलॉजी का लाभ आपको मिलने वाला है, क्योंकि आने वाले दिनों में संस्कृत के छात्र टेक्नोलॉजी डेवलपमेंट में काम करते हैं। ऐसा यदि होगा तो अन्य इंस्टीट्यूशन, गूगल जैसा इंस्टीट्यूशन भी संस्कृत छात्रों को हायर कर सकता है। तो इस कारण मैं इसको ट्रेनिंग भी मानता हूं, और आगे आने वाले दिनों में आपके भविष्य भी इसमें है। तो ये दोनों दृष्टि से आपका सहयोग चाहते हुए भवतां सर्वेषां महान् कालः अत्र भवद्भिः दत्तः। एतत् आयोजनार्थम् अस्माकं विश्वविद्यालयस्य शैक्षिकविभागस्य सर्वान् अधिकारिणः अहं सर्वथा अभिनन्दामि, धन्यवादांश्च ज्ञापयामि। आचार्य श्री चमुकृष्णशास्त्रिभिः महान् समयः दत्तः, प्रेरणा च दत्ता। बुद्धचन्द्रशेखर महाभागेन अत्र अस्माकं अग्रेपि सहयोगः दीयते। अतः इदम् आदिमं, ये आपका कार्य आज पहला है, तो आगे आपका काम कार्य, इसलिए धन्यवाद अभी पूर्ण नहीं होगा। जब हम दोनों का कार्य आगे चलेगा तब हम धन्यवाद पात्र बनेंगे। इसी शब्द से एकवारं सर्वेषां नमस्कारान् विधाय विरमामि विस्तरामि। धन्यवादः आचार्याः। नूनं भवतां निर्देशेन, भवतां दृढनिश्चयेन च कार्यमिदं सम्पाद्यते इति आशासे। साम्प्रतं सत्रेऽस्मिन् उपस्थितानां समेषां कृते धन्यवादान् अर्पयितुं विश्वविद्यालयस्य परीक्षा नियन्त्रकवर्यान् आचार्यान् पवन कुमार वर्यान् अहं प्रार्थयामि, ते समेषां धन्यवादान् अर्पयन्तु इति समेषां कृते। आचार्यः। ज्ञानानंदमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे। सभायै नमः। सभापतिभ्यश्च महदं प्रमोदस्थानम् अस्माकं सर्वेषां कृते अद्य यत् केन्द्रीय संस्कृत विश्वविद्यालयेन अनुवादिनी तत्रांश परिचयसत्रे अस्मिन् संस्कृत द्वारा भारतीय भाषाणां विकासः इति विषयम् आदाय काचित् परिचर्चा साम्प्रतं समायोजिता इति। तत्र विशिष्य कार्यक्रमस्य अस्य मुख्य वक्तृत्वेन मुख्य अतिथिरूपेण च सम्प्राप्ताः वर्तन्ते भारतीय भाषा समितेः अध्यक्षाः श्रीमन्तः पद्मश्री चमुकृशास्त्री महोदयाः। तत्र भवद्भ्यः श्रीमद्भ्यः वयं केन्द्रीय संस्कृत विश्वविद्यालय पक्षतः आधमण्यं विनिवेदयामः, कार्तज्ञं च समर्पयामः। धन्यवादाः सर। एवमेव अत्र सम्प्राप्ताः वर्तन्ते केन्द्रीय संस्कृत विश्वविद्यालयस्य अस्य सम्माननीयाः कुलपतयः आचार्याः प्रोफेसर श्रीनिवास वर्खिडी महोदयाः, ये च अस्य कार्यक्रमस्य अध्यक्षाः वर्तन्ते। तत्र भवद्भ्यः श्रीमद्भ्यः वयं कार्तज्ञम् आधमण्यं च समर्पयामः। धन्यवादाः। एवमेव अत्र सम्प्राप्ताः वर्तन्ते तत्र गेस्ट ऑफ ऑनर रूपेण सम्मानित अतिथयः श्रीमन्तः डॉक्टर बुद्धचंद्र शेखर महोदयाः, मुख्य समन्वयकाः अधिकारिणः अखिल भारतीय तकनीकी परिषद। So we would like to thank you, sir, for your kind words and thought-provoking lecture, which has really enlightened us and also enriched us
इन दिस टॉपिक। हम आपके प्रति हृदय से आभार व्यक्त करते हैं। धन्यवाद सर। एवमेव अत्र सम्प्राप्ताः वर्तन्ते अस्माकं विश्वविद्यालयस्य अस्य अधिष्ठातारः सम्माननीयः प्रोफेसर बनवाली विश्वाल महोदयाः, सर्वेपि परिसराणां निदेशकाः एवं च आदर्श महाविद्यालयानां सम्बद्ध महाविद्यालयानां प्राचार्याः, अन्ये च समुपस्थिताः आचार्याः, अन्ये च अधिष्ठातारः, छात्राः, तत्र भवद्भ्यः सर्वेभ्यः वयं कार्तज्ञं विनिवेदयामः। अत्र समुपस्थिताः वर्तन्ते एकलव्य परिसरस्य निदेशकाः श्रीमन्तः प्रोफेसर सुकांत कुमार सेनापति महोदयाः, कार्यक्रमस्य संचालकाः डॉक्टर चक्रधर मेहर महोदयाः, तत्र भवद्भ्यः वयं कार्तज्ञं विनिवेदयामः। एक बारं पुनः तत्र भवद्भ्यः श्रीमद्भ्यः सर्वेभ्यः वयं कार्तज्ञं विनिवेद्य अहं विरमामि अत्रैव। धन्यवादाः। साम्प्रतम् अध्यक्षवर्याणाम् आदेशेन शान्तिमन्त्रैः सभामिवां समापयामः इति कामये। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। ओम पुनर्मिलामः। धन्यवादाः।